आपके लिए एक रक्षा मंत्र बोल रहा हूं 3 बार। कितनी बार? 3 बार। हाँ, कोई भी दुश्मनों ने यंत्र मंत्र टोटका किया हो, परयंत्र, परयंत्र, पर यानी दूजा, दूजा आदमी, दूसरा आदमी, अपना यंत्र का, अपने मंत्र का, अपनी पूजा की रक्षा हो। क्या हो? रक्षा हो। और दूसरों ने हमारे ऊपर किया हो, उन सब का नाश हो। क्या हो? नाश हो। ये आप लिख नहीं पाओगे, सुनो, आप लिख नहीं पाओगे, आपके लिखने से भी बहुत ऊंचा है काम, आपकी वश की बात नहीं है कि इसको लिख सकोगे। कभी भी सुनना हो तो यूट्यूब से निकाल के हमारे मीडिया के जो एजेंसी वाले हैं इसको अलग से यूट्यूब वीडियो में डाल देंगे, सुन लिया करो। इसको आप लिख पाओगे ऐसे मुझे लगता नहीं, फिर कोशिश कर लेना आप लिखने की, आपकी शक्ति हो तो लिख लेना, मैं मना नहीं करता। हाथ जोड़ के रख बेटा, हाथ जोड़ो। अंकित सेठ हाथ जोड़ो। ओम क्षाम क्षीम क्षूम क्षैम क्षौम श्री क्षेत्रपालाय कृष्ण गौरव कांचन दूसर कपिल वर्णाय काल मेघ मेघनाद गिरि विदारण हलादन प्रहलादन कंचक गौम कभूषण दुरित विदारण दुरितारि प्रियंकर प्रेतनाथ प्रभृति विंशति भुजा दंडाय भरभर केशाय जटाझूट मंडिताय वासुकी कृत जिनोपविताय तक्षक कृत मेकलाय शेषकृतहाराय नानायुधहस्ताय चिंगचर्माभरणाय प्रेतासनाय कुकरवागनाय त्रैलोचनाय आनंद भैरवाध्यष्ट भैरव परिवृताय चतुष्षष्टि योगिनी मध्यगताय क्षी क्षेत्रपाल देवाय मम पूर्ण रक्षां कुरु कुरु परकृत मंत्र तंत्र यंत्र विच्छेदनं कुरु कुरु मम गृह रक्षां परिवार रक्षां कुरु कुरु स्वाहा। ये लिख पाते क्या? इसलिए सुनो, इसको एक यूट्यूब में डाल देंगे वीडियो में, उसको देख के लिखने की कोशिश करना आराम से बैठ के। अबे मैं बोलते समय में आपका लिखना पॉसिबल नहीं है। ओम चाम क्षीम क्षूम क्षैम सोम साक्षी क्षेत्रपाल दे क्षेत्रपालाय कृष्ण गौरव कांचन दूसर कपिल वर्णाय काल मेघ मेघनाद गिरि विदारण हलादन प्रहलादन कंचक गौमुख भूषण दुरित विदारण दुरितारि प्रियंकर प्रेतनाथ प्रभृति विंशति भुजा दंडाय भरभर केशाय जटा झूट मंडिताय वासुकी कृत जिनोपविताय तक्षक कृत मेकलाय शेष कृतहाराय नानायुधहस्ताय सिंह चर्माभरणाय प्रेतासनाय कुक्कुरभागनाय त्रैलोचनाय आनंद भैरवाध्यष्ट भैरव परिवृताय चतुष्षष्टि योगिनी मध्यगताय क्षी भटुक भैरवनाथाय मम सर्वरक्षां कुरु कुरु परकृत मंत्र तंत्र यंत्र विच्छेदनं कुरु कुरु मम गृह रक्षां कुरु कुरु मम परिवार रक्षां कुरु कुरु स्वाहा। ओम क्षाम क्षीं क्षूं क्षैं क्षौं क्षी क्षेत्रपालाय कृष्ण गौरव कांचन दूसर कपिल वर्णाय काल मेघ मेघनाद गिरि विदारण हलादन प्रहलादन कंचक गौमुख भूषण दुरित विदारण दुरितारि प्रियंकर प्रेतनाथ प्रभृते विंशति भुजा दंडाय बर्बर केशाय जटाजूट मंडिताय वासुकी कृत जिनोपविताय तक्षकृत मेकलाय शेषकृतहाराय नानायुधहस्ताय चिंगचर्माभरणाय प्रेतासनाय कुक्रवागनाय त्रैलोचनाय आनंद भैरवाध्यष्ट भैरव परिवृताय चतुष्षष्टि योगिनी मध्यगताय श्री क्षेत्रपाल देवाय मम सर्वरक्षां कुरु कुरु परकृत मंत्र तंत्र यंत्र विच्छेदनं कुरु कुरु मम गृह रक्षां कुरु कुरु परिवार रक्षां कुरु कुरु स्वाहा। ओम ह्रीं बं बटुकाय भैरवाय देवी पुत्राय दंडधराय भक्ताभीष्टकराय वरदाय शंकराय भद्रंकराय भद्राकाराय महाराजाधिराजाय राजराजेश्वराय त्रैलोक्यनाथाय सर्वशत्रु संहारकारिणे महाश्मशानवासिने ये हि प्रचंड प्रचंड कह कह बद बद घातय घातय स्वतेजोंसुभैर्ज्वल ज्वल प्रज्वल प्रज्वल प्रसन्नो भव प्रक्रम प्रक्रम सर्वलोकराजानां राजपुत्राणां तत्कलत्र मन्त्री ग्रामसहस्राणां मे वशमानयानय परसैन्य बल विध्वंसय विध्वंसय ग्रासय ग्रासय आकाशमार्गे दिग्मार्गे पातालमार्गे स्वपराक्रमं दर्शय दर्शय सर्वदुष्ट प्रदुष्टान् शीघ्रं मर्दय मर्दय दण्डय दण्डय राम राम ह्रीं ह्रीं क्रौं क्रौं घोराय अघोराय वीर वीरेश्वराय बटुकनाथाय। मम सर्व उपद्रवनाशिने सर्व उपद्रवहारिणे धर्मार्थकाममोक्षफलदायिने द्वादशमूर्तये सहस्रमूर्तये आनन्दमूर्तये अनन्तमूर्तये द्विपञ्चाशत्स्वरूपिणे वाग्व्यापारप्रसारिणे नमोऽस्तु वरदायिने। मम कार्ये आविशाविश प्रविश प्रविश सर्वसिद्धिं कुरु कुरु स्वाहा। ॐ ह्रीं बं बटुकाय भैरवाय देवी पुत्राय दण्डधराय भक्ताभीष्टकराय वरदाय शङ्कराय भद्रङ्कराय भद्राकाराय महाराजाधिराजाय राजराजेश्वराय त्रैलोक्यनाथाय सर्वशत्रुसंहारकारिणे महाश्मशानवासिने येहि प्रचण्ड प्रचण्ड कः कः वद वद गाते गाते स्वतेजोंसुभिर्ज्वल ज्वल प्रज्वल प्रज्वल प्रसन्नो भव प्रक्रम प्रक्रम सर्वलोकराजानां राजपुत्राणां तत्कलत्रमन्त्री ग्रामसहस्राणां मे वशमानय आनय परसैन्यबलविध्वंसय विध्वंसय ग्रासय ग्रासय आकाशमार्गे दिग्मार्गे पातालमार्गे स्वपराक्रमं दर्शय दर्शय सर्वदुष्टप्रदुष्टान् शीघ्रं मर्दय मर्दय दण्डय दण्डय राम राम ह्रीं ह्रीं क्रौं क्रौं घोराय अघोराय वीरवीरेश्वराय बटुकनाथाय महाप्रबोधरूपिणे सकललोकैकभर्त्रे सकललोकैककर्त्रे सकलनिगमगुह्याय आपदुन्मोचनाय बन्दी शृङ्खलात्रोटकाय परकृत्या प्रयोगनाशनाय परमसाम्भवाय भूतप्रेतपिशाच ब्रह्मराक्षसकुलान् निराकुलकारिणे सर्व उपद्रवहारिणे धर्म अर्थ काम मोक्षफलदायिने द्वादशमूर्तये सहस्रमूर्तये आनन्दमूर्तये अनन्तमूर्तये द्विपञ्चाशत्स्वरूपिणे वाग्व्यापारप्रसारिणे नमोऽस्तु वरदायिने। मम कार्ये आविशाविश प्रविश प्रविश सर्वसिद्धिं कुरु कुरु स्वाहा। ॐ ह्रीं बं बटुकाय भैरवाय देवी पुत्राय दण्डधराय भक्ताभीष्टकराय वरदाय शङ्कराय भद्रङ्कराय भद्राकाराय महाराजाधिराजाय राजराजेश्वराय त्रैलोक्यनाथाय सर्वशत्रुसंहारकारिणे महाश्मशानवासिने येहि प्रचण्ड प्रचण्ड कः कः वद वद गातय गातय स्वतेजोंसुभिर्ज्वल ज्वल प्रज्वल प्रज्वल प्रसन्नो भव प्रक्रम प्रक्रम सर्वलोकराजानां राजपुत्राणां तत्कलत्रमन्त्री ग्रामसहस्राणां मे वशमानय आनय परसैन्यबलविध्वंसय विध्वंसय ग्रासय ग्रासय आकाशमार्गे दिग्मार्गे पातालमार्गे स्वपराक्रमं दर्शय दर्शय सर्वदुष्टप्रदुष्टान् शीघ्रं मर्दय मर्दय दण्डय दण्डय राम राम ह्रीं ह्रीं क्रौं क्रौं घोराय अघोराय वीरवीरेश्वराय बटुकनाथाय महाप्रबोधरूपिणे सकललोकैकभर्त्रे सकललोकैककर्त्रे सकलनिगमगुह्याय आपदुन्मोचनाय बन्दी शृङ्खलात्रोटकाय परकृत्या प्रयोगनाशनाय परमसाम्भवाय भूतप्रेतपिशाच ब्रह्मराक्षसकुलान् निराकुलकारिणे सर्व उपद्रवहारिणे धर्म अर्थ काम मोक्षफलदायिने द्वादशमूर्तये सहस्रमूर्तये आनन्दमूर्तये अनन्तमूर्तये द्विपञ्चाशत्स्वरूपिणे वाग्व्यापारप्रसारिणे नमोऽस्तु वरदायिने। मम कार्ये आविशाविश प्रविश प्रविश सर्वसिद्धिं कुरु कुरु स्वाहा। ॐ स्वानध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो भैरवः प्रचोदयात्। ॐ असिताङ्गभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ रुरुभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ चण्डभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ क्रोधनभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ उन्मत्तभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ कपालभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ भीषणभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ संहारभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ चतुष्षष्टिभैरवाय रक्षां कुरु कुरु स्वाहा। ॐ शतभैरवाय सहस्रभैरवाय लक्षभैरवाय कोटिभैरवाय अनन्तकोटिभैरवाय अनन्तानन्तानन्तानन्तानन्तानन्त अनन्तानन्तकोटिकोटिकोटिकोटिभैरवाय। रक्षां कुरु कुरु स्वाहा। धन्यवाद इस वीडियो को देखने के लिए। हमारे चैनल स्पिरिचुअल वैदिक मंत्र को सब्सक्राइब करें और बेल आइकन दबाएं ताकि आपको हमारे आगामी वीडियो समय पर प्राप्त होते रहें।